श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे सप्तमः सर्गः। एवमुक्तस्तु सुग्रीवः रामेणार्तेन वानरः अब्रवीत् प्राञ्जलिर्वाक्यं स बाष्पं बाष्पगद्गदः। न जाने निलयं तस्य सर्वथा पापरक्षसः सामर्थ्यं विक्रमं वापि दौष्कुले यस्य वा कुलम्। सत्यं तु प्रतिजानामि त्यज शोकमरिन्दमा करिष्यामि तथा यत्नं यथा प्राप्स्यसि मैथिलीम्। रावणं सगणं हत्वा परितोष्यात्मपौरुषं तथास्मि कर्ता न चिरात् यथा प्रीतो भविष्यसि। अलं वैक्लव्यमालम्ब्य धैर्यमात्मगतं स्मरा त्वद्विधानां न सदृशं ईदृशं बुद्धिलाघवम्। मयापि व्यसनं प्राप्तं भार्या विरहजं महत् नाहमेवं हि शोचामि धैर्यं न च परित्यजे। नाहं तामनुशोचामि प्राकृतो वानरोऽपि सन् महात्मा च विनीतश्च किं पुनः धृतिमान् भवान्। बाष्पमापतितं धैर्यात् निग्रहीतुं त्वमर्हसि मर्यादां सत्त्वयुक्तानां धृतिं नोत्स्रष्टुमर्हसि। व्यसने वार्धकृच्छ्रे वा भये वा जीवितान्तगे विमृशंश्च स्वया बुद्ध्या धृतिमान्नावसीदति। बालिशस्तु नरो नित्यं वैक्लव्यं योऽनुवर्तते स मज्जत्यवशः शोके भाराक्रान्ते वनौर्जले। येषोऽञ्जलिर्मया बद्धः प्रणयात् त्वां प्रसादये पौरुषं श्रेयशोकस्य नान्तरं दातुमर्हसि। ये शोकमनुवर्तन्ते न तेषां विद्यते सुखं तेजश्च क्षीयते तेषां न त्वं शोचितुमर्हसि। शोकेनाभिप्रपन्नस्य जीविते चापि संशयः स शोकं त्यज राजेन्द्र धैर्यमाश्रय केवलम्। हितं वयस्य भावेन ब्रूमि नोपदिशामि ते वयस्यतां पूजयन्मे न त्वं शोचितुमर्हसि। मधुरं सान्त्वितस्तेन सुग्रीवेण स राघवः मुखमश्रुपरिक्लिन्नं वस्त्रान्तेन प्रमार्जयत्। प्रकृतिस्थस्तु काकुत्स्थः
सुग्रीववचनात् प्रभुः सम्परिष्वज्य सुग्रीवम् इदं वचनमब्रवीत्। कर्तव्यं यद्वयस्येन स्निग्धेन च हितेन च अनुरूपं च युक्तं च कृतं सुग्रीव तत्त्वया। एष च प्रकृतिस्थोऽहम् अनुनीतस्त्वया सखे दुर्लभो हि दृशो बन्धुः अस्मिन् काले विशेषतः। किं तु यत्नस्त्वया कार्यः मैथिल्याः परिमार्गणे राक्षसस्य च रौद्रस्य रावणस्य दुरात्मनः। मया च यदनुष्ठेयं विश्रब्धेन तदुच्यताम् वर्षास्विव च सुक्षेत्रे सर्वं सम्पद्यते तव। मया च यदिदं वाक्यम् अभिमानात् समीरितं तत्त्वया हरिशार्दूल तत्त्वमित्युपधार्यताम्। अनृतं नोक्तपूर्वं मे न च वक्ष्ये कदाचन एतत्ते प्रतिजानामि सत्येनैव शपाम्यहम्। ततः प्रहृष्टः सुग्रीवः वानरैः सचिवैः सह राघवस्य वचः श्रुत्वा प्रतिज्ञातं विशेषतः। एवमेकान्तसम्पृक्तौ ततस्तौ नरवानरौ उभावन्योन्यसदृशं सुखदुःखमभाषताम्। महानुभावस्य वचो निशम्य हरिर्नृपाणामधिपस्य तस्य कृतं समेने हरिवीरमुख्यः तदा च कार्यं हृदयेन विद्वान्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 7मः सर्गः।